वेल्कं टु दैवास् दैविकं विनायकर्गायत्री ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो धन्ति प्रचोदयात् श्रीसुब्रह्मण्यर्गायत्री ॐ तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नो षण्मुखः प्रचोदयात् श्रीरुद्रगायत्री ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् श्रीलक्ष्मीगायत्री ॐ महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्रीसरस्वतीगायत्री ॐ वागदेव्य विमहे विरंची पत्ई च धीमह तो श्री दुर्गा गायत्री ओम कात्यायनाय कन्या कायनाय विमहे कन्याकुम च धीमह तो दुर्गी गायत्री ओम दामोदराय विमे रुक्मिणीवल्लभाय धीमहि तन्नो कृष्णः प्रचोदयात् श्रीरामर्गायत्री ॐ दाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात् श्रीमहाविष्णुगायत्री ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् श्री नरसिंह गायत्री ओम वज्रनागाय विद्महे तीक्ष्ण दमष्ट्राय धीमहि तन्नो नारसिंह प्रचोदयात् श्री शास्ता गायत्री ओम भूतनाथाय विद्महे भवनंदनाय धीमहि तन्नो शास्ता प्रचोदयात् श्री आञ्जनेयर्गायत्री ॐ आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत्प्रचोदयात् श्री आदिशेषन् गायत्री ॐ सहस्रशीर्षाय विद्महे विष्णुतल्पाय धीमहि तन्नो नागप्रचोदयात् श्रीलक्ष्मी हयग्रीवगायत्री ॐ वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंसः प्रचोदयात् श्री श्रीश्रीनिवासगायत्री ॐ निरञ्जनाय विद्महे निराभासाय धीमहि तन्नो श्रीनिवासः प्रचोदयात् श्रीगरुडगायत्री ॐ तत्पुरुषाय विद्महे स्वर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् श्रीनन्दीश्वरगायत्री ॐ तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दिः प्रचोदयात् श्रीदक्षिणामूर्तिगायत्री ॐ दक्षिणामूर्त्यै च विद्महे ध्यानहस्ताय धीमहि तन्नो दीशः प्रचोदयात् श्रीब्रह्मगायत्री ॐ वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् श्रीकालिगायत्री ॐ कालिकायै च विद्महे श्मशानवासिन्यै च धीमहि तन्नो अघोरः प्रचोदयात् स्वर्ण आकर्षणभैरवगायत्री ॐ भैरवाय विद्महे हरिहरब्रह्मात्मकाय धीमहि तन्नो स्वर्णाकर्षणभैरवः प्रचोदयात् श्रीकालभैरवगायत्री ॐ कालध्वजाय विद्महे कुलस्ताय धीमह तन्नो भैरव गायत्री ओम अश्वत्जा विद्महे पाशहस्ताय धीमह तन्नो सूर्य चंद्र प्रचोदयात चंद्रगात्री विद्महे पद्मये हेमूपा धीमहि तन्नो चंद्र प्रचोदयात् अंगारक गायत्री ओम वीरत्वजाय विद्महे विघ्नहस्ताय धीमहि तन्नो अंगारक प्रचोदयात् भूत गायत्री ओम गजत्वजाय विद्महे शुकहस्ताय धीमहि तन्नो भूत प्रचोदयात् गुरु गायत्री ओम वृषभत्वजाय विद्महे गृणिहस्ताय धीमह तन्नो गुरु प्रचोदयात् शुक्र गायत्री ओम अश्वत्वजाय विद्महे धनुर्हस्ताय धीमह तन्नो शुक्र प्रचोदयात् शनि गायत्री ओम काकत्वजाय विद्महे खड्गहस्ताय धीमहि तन्नो शनि प्रचोदयात् रागुगायत्री ॐ नागत्वजाय विद्महे पद्महस्ताय धीमहि तन्नो रागुप्रचोदयात् केतुगायत्री ॐ अश्वत्वजाय विद्महे शूलहस्ताय धीमहि तन्नो केतुः प्रचोदयात् नवग्रहशान्ति आदित्याय च सोमाय मङ्गलाय बुधाय च गुरुशुक्रशनीश्वराय राघुवे केतुवे नमः वरुणगायत्री ॐ जलबिम्बाय विद्महे नीलपुरुषाय धीमहि तन्नो वरुणः प्रचोदयात् श्री अन्नपूर्णि ॐ भगवत्यै विद्महे माहेश्वर्यै धीमहि तन्नो अन्नपूर्णा प्रचोदयात् कुबेरगायत्री ॐ यक्षराजाय विद्महे वैश्रवणाय धीमहि तन्नो कुबेरः प्रचोदयात्